कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रणम्य परया मुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराव्यय त्वत्तः श्रुतम् महादेव सर्वम् नाम सहस्रकम् नटेशस्य तु नामानि न श्रुतानि मया प्रभो असकृत्प्रार्थितोऽपि त्वम् न तत्कथितवानसि इदानीम् कृपया शम्भो वद वाञ्छाभिपूर्तये। श्रीशिव उवाच साधु साधु महादेवी पृष्टम् सर्वजगद्हितम् पुरा नारायण श्रीमान् लोकरक्षापरायणः क्षीराब्धौ सुचिरम् कालम् साम्बमूर्तिधरम् शिवम् मामेकाग्रेण चित्तेन ध्यायन्यवसदच्युतः तपसा तस्य सन्तुष्टः प्रसन्नोऽहम् कृपावशात् ध्यानात् समुत्थितो विष्णुर्लक्ष्म्या माम् पर्यपूजयत् तुष्टावविविधैः स्तोत्रैर्वेदवेदान्तसंहितैः वरम् वरय हे वत्स यदिष्टम् मनसि स्थितम् तत्ते दास्यामि न चिरादित्युक्तः कमलेक्षणः प्राह माम् परया भक्त्या वरम् दास्यसि चेत् प्रभो रक्षार्थम् सर्वजगताम् असुराणाम् क्षयाय च सर्वात्म्ययोगसिद्ध्यर्थम् मन्त्रमेकम् ममादिश इति सम्प्रार्थितस्तेन माधवेनाहमम्बिके संचिन्त्यात् उत्तमम् स्तोत्रम् सर्वेषाम् सर्वसिद्धिदम् नटेश नाम साहस्रम् उक्तवानस्मि विष्णवे तेन जित्वा असुरान् सर्वान् ररक्ष सकलम् जगत् सर्वात्म्ययोगसिद्धिम् च प्राप्तवानम्बुजे क्षणः तदेव प्रार्थयस्यद्य नाम साहस्रमम्बिके पठनान्मननाद्यस्य नृत्तम् दर्शयति प्रभुः सर्वपापहरम् पुण्यम् सर्वरक्षाकरम् नृणाम् सर्वैश्वर्यप्रदम् सर्वसिद्धिदम् मुक्तिदम् परम् वक्ष्यामि शृणुहे देवी नाम साहस्रमुत्तमम्। ॐ अस्य श्रीनटेश्वर नाम सहस्रमाला महामन्त्रस्य सदाशिव ऋषिः महाविराट् छन्दः श्रीमन्नटेश्वरो देवता। ॐ श्रीशिवाय नम इति बीजम् ॐ अनन्तशक्तये नम इति शक्तिः ॐ श्रीमहेश्वराय नम इति कीलकम् श्रीनटेश्वरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ नम्याय नमः अङ्गुष्ठाभ्याम् नमः ॐ स्वाहा नमः तर्जनीभ्याम् स्वाहा ॐ वषट्काराय नमः मध्यमाभ्याम् वषट् ॐ हुङ्काराय नमः अनामिकाभ्याम् हुम् ॐ वौषट्काराय नमः कनिष्ठिकाभ्याम् वौषट् ॐ फट्कराय नमः करतलकरपृष्ठाभ्याम् फट् ॐ नम्याय नमः हृदयाय नमः ॐ स्वाहा नमः शिरसे स्वाहा ॐ वषट्काराय नमः शिखायै वषट् ॐ हुङ्काराय नमः कवचाय हुम् ॐ वौषट्काराय नमः नेत्रत्रयाय वौषट् ॐ फट्कराय नमः अस्त्राय फट् ॐ भूर्भुवः सुवरो इति दिग्बन्धः। ध्यानम् ध्यायेत् कोटिरविप्रभम् त्रिनयनम् शीतांशु गङ्गाधरम् दक्षाङ्घ्रिस्थितवामकुञ्चितपदम् शार्दूलचर्माम्बरम् वह्निम् डोलकराभयम् डमरुकम् वामे शिवाम् श्यामलाम् कल्हारम् जपसृक्षुकम् कटिकराम् देवीम् नटेशम् प्रभुम् ऊरुन्याससुडोलवह्निशुकभृद्वामम् कराम्बोरुहम् ढक्काच्छाक्षश्रगुत्पलाभयकरम् वामम् पदम् कुञ्चितम् उद्धृत्याधरभूतपृष्ठविलसद्दक्षाङ्घ्रिम् अर्धाम्बिकम्
सामी वस्त्रसुवेलिदृक्कुचभरं ध्यायेन्नटं मेलनम् ध्यायेदात्मविमोहसंस्थितपदं रक्तांशुकं शङ्करम् किञ्चित् कुञ्चितवामपादमतुलं व्यालं बबाहुं त्रिभिः वामे पौण्ड्रधनुश्च पाशदहनौ दक्षे करैश्चाभयम् पौष्पं मार्गणमङ्कुशं डमरुकं बिभ्राणमच्छच्छविम् श्रीशिव श्रीशिवानाथ श्रीमान् श्रीपतिपूजितः शिवङ्करः शिवतरः शिष्टहृष्टः शिवागमः अखण्डानन्दचिद्रूपः परमानन्दताण्डवः अपस्मृतिन्यस्तपादः कृत्तिवासाः कृपाकरः कालीवादः प्रियः कालः कालातीतः कलाधरः कालनेता कालहन्ता कालचक्रप्रवर्तकः कालज्ञः कामदः कान्तः कामारिः कामपालकः कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः कालकण्ठः कालकालः कालकूटविशासनः कृतज्ञः कृतिसारज्ञः कृशानुः कृष्णपिङ्गळः करिचर्माम्बरधरः कपाली कलुषापहः कपालमालाभरणः कङ्कालः कलिनाशनः कैलासवासी कामेशः कविः कपटवर्जितः कमनीयः कलानाथशेखरः कम्बुगन्धरः कन्दर्पकोटिसदृशः कपर्दी कमलाननः कराब्जधृतकालाग्निः कदम्बकुसुमारुणः कमनीयनिजानन्दमुद्राञ्चितकराम्बुजः स्फुरड्डमरुनिध्वाननिर्जिताम्बोधिनिस्वनः उद्दण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डकाण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यप्रमाणज्ञो भ्रमरायितनाट्यकृत् वियदादिजगत्स्रष्टा विविधानन्ददायकः विकाररहितो विष्णुर्विराडीशो विराण्मयः विराड्हृदय पद्मस्थो विधिर्विश्वाधिको विभुः वीरभद्रो विशालाक्षो विष्णुबाणो विशाम्पतिः विद्यानिधिर्विरूपाक्षो विश्वयोनिर्वृषध्वजः विरूपो विश्वदिग्व्यापी वीतशोको विरोचनः व्योमकेशो व्योममूर्तिर्व्योमाकारो व्ययाकृतिः व्याघ्रपादप्रियो व्याघ्रचर्मधृद्व्याधिनाशनः व्याकृतो व्यापृतो व्यापी व्याप्य साक्षी विशारदः व्यामोहनाशनो व्यासो व्याख्यामुद्रालसत्करः वरदो वामनो वन्द्यो वरिष्ठो वज्रवर्मभृत् वेदवेद्यो वेदरूपो वेदवेदान्तवित्तमः वेदार्थविद्वेदयोनिर्वेदाङ्गो वेदसंस्तुतः वैकुण्ठवल्लभो अवर्ष्यो वैश्वानरविलोचनः समस्तभुवनव्यापी समृद्धिः सततोदितिः सूक्ष्मात् सूक्ष्मतरः सूर्यः सूक्ष्मस्थूलस्त्ववर्जितः जन्मुकन्याधरो जन्मजरा मृत्युनिवारकः शूरसेनः शुभाकारः शुभ्रमूर्तिः शुचिस्मितः अनर्घरत्नखचितकिरीटो निकटे स्थितः सुधारूपः सुराध्यक्षः शुभ्रो सुखघनः सुधीः भद्रो भद्रप्रदो भद्रवाहनो भक्तवत्सलः भगनेत्रहरो भर्गो भगग्नो भक्तिमन्निधिः अरुणः शरणः शर्वः शरण्यः शर्मदः शिवः पवित्रः परमोदारः परमापन्निवारकः सनातनः समः सत्यः सत्यवादी समृद्धिदः धन्वी धनाधिपो धन्यो धर्मगोप्ता धराधिपः तरुणस्तारकस्ताम्रस्तरिष्णुस्तत्त्वबोधकः राजराजेश्वरो रम्यो रात्रिञ्चरविनाशनः गह्वरेष्ठो गणाधीशो गणेशो गतिवर्जितः
पतञ्जलिः प्राणनाथः परापरविवर्जितः परमात्मा परं ज्योतिः परमेष्ठी परात्परः नारसिंहो नगाध्यक्षो नादान्तो नादवर्जितः नमदानन्ददो नम्यो नगराजनिकेतनः दैव्योऽभिषक्प्रमाणज्ञो ब्रह्मण्यो ब्राह्मणात्मकः कृताकृतः कृशः कृष्णः शान्तिदः शरभाकृतिः ब्रह्मविद्याप्रदो ब्रह्म बृहद्गर्भो बृहस्पतिः सद्यो जातः सदाराध्यः सामगः सामसंस्तुतः अघोरो अद्भुतचारित्र आनन्दवपुरग्रणीः सर्वविद्यानामीशान ईश्वरानामधीश्वरः सर्वार्थः सर्वधातुष्टः सर्वशास्त्रार्थसम्मतः सर्वज्ञः सर्वदस्थानः सर्वेशः समरप्रियः जनार्दनो जगत्स्वामी जन्मकर्म निवारकः मोचको मोघविच्छेत्ता मोदनीयो महाप्रभुः युक्तकेशो विविशदो विश्वक्सेनो विशोधकः सहस्राक्षः सहस्राङ्घ्रिः सहस्रवदनाम्बुजः सहस्राक्षार्चितः सम्राट् सन्धाता सम्पदालयः बभ्रुर्बहुविधाकारो बलप्रमथनो बली मनोभर्ता मनोगम्यो मननैकपरायणः उदासीन उपद्रष्टा मौनगम्यो मुनीश्वरः अमानी मदनो अमन्युरमानो मानदो मनुः यशस्वी यजमानात्मा यज्ञभोग्यजनप्रियः मीढुष्टमो मृगधरो मृगण्डुतनयप्रियः पुरुहूतः पुरद्वेषी पुरत्रयविहारवान् पुण्यः पुमान् पुरिशयः पूषा पूर्णः पुरातनः शयानः शन्तमः शान्तः शासकः श्यामलाप्रियः भावज्ञो बन्धविच्छेत्ता भावातीतो अभयङ्करः मनीषी मनुजाधीशो मिथ्या प्रत्ययनाशनः निरञ्जनो नित्यशुद्धो नित्यबुद्धो निराश्रयः निर्विकल्पो निरालम्बो निर्विकारो निरामयः निरङ्कुशो निराधारो निरपायो निरत्ययः गुहाशयो गुणातीतो गुरुमूर्तिर्गुहप्रियः प्रमाणः प्रणवः प्राज्ञः प्राणदः प्राणनायकः सूत्रात्मा सुलभः स्वच्छः सूदरः सुन्दराननः कपालमालालङ्कारः कालान्तकवपुर्धरः दुराराध्यो दुराघर्षो दुष्टदूरो दुरासदः दुर्विज्ञेयो दुराचारनाशनो दुर्मदान्तकः सर्वेश्वरः सर्वसाक्षी सर्वात्मा साक्षिवर्जितः सर्वद्वन्द्वक्षयकरः सर्वापद्विनिवारकः सर्वप्रियतमः सर्वदारिद्र्यक्लेशनाशनः द्रष्टादर्शयिता दान्तो दक्षिणामूर्तिरूपभृत् दक्षाध्वरहरो दक्षो दहरस्थो दयानिधिः समदृष्टिः सत्यकामः सनकादिमुनिस्तुतः पतिः पञ्चत्वनिर्मुक्तः पञ्चकृत्यपरायणः पञ्चयज्ञः प्रियः पञ्चप्राणाधिपतिरव्ययः पञ्चभूतः प्रभुः पञ्चपूजा सन्तुष्टमानसः विघ्नेश्वरो विघ्नहन्ता शक्तिपाणिश्वरोद्भवः गूढो गुह्यतमो गोप्यो गोरक्षिगणसेवितः सुव्रतः सत्यसङ्कल्पः स्वसंवेद्यः सुखावहः योगगम्यो योगनिष्ठो योगानन्दो युधिष्ठिरः तत्त्वावबोधस्तत्त्वेषस्तत्त्वभावस्तपोनिधिः अक्षरस्त्र्यक्षरस्त्र्यक्षः पक्षपातविवर्जितः माणिभद्रार्चितो मान्यो मायावी मान्त्रिको महान् कुठारभृत्कुलाद्रीशः कुञ्चितैकपदाम्बुजः यक्षराज्ञफलतो